प्रत्यङ्गिरा कवचम्। ह्रीं ॐ देवदेव महादेव सर्वज्ञ करुणानिधे प्रत्यङ्गिरायाः कवचं सर्वरक्षाकरं क्षूनृणाम् जगन्माङ्गलिकं नाम प्रसिद्धं भुवनत्रये सर्वरक्षाकरं नृणां रहस्यमपि तवया। शिव उवाच शृणु कल्याणी वक्ष्यामि कवचं शत्रुनिग्रहम् परप्रेक्षितकर्माणि तत्र शल्यादिवक्षणम् महाभीक्षारशमनं सर्वकार्यप्रदं नृणां परसेनासमूहे च राज्ञामुद्दिश्य मण्डलात् जपमात्रेण देवेशि शम्य उच्चाटनं भवेत् सर्वतन्त्रप्रशमनं कारागृहविमोचनं क्षयापस्मारकुष्ठादि तापज्वरनिवारणं पुत्रदं धनदं श्रीदं पुण्यदं पापनाशनं वस्यप्रदं महाशाक्यां विशेषाशत्रुनाशनं सर्वरक्षापरं शून्यग्रहपीडाविनाशनं बिन्दुत्रिकोणं त्वदा पञ्चकोणं दलाष्टकं षोडशपत्रवृत्तं मही पुरेणावृतमम्बुजाक्षी लिखेत् मनोरञ्जनमग्रतोऽपि यां यां पुरीं याति रिपुप्रयोगात् स्वदं निवृत्त्या रघुनाथबीजात् महीपुरात् पूर्वमेव द्वात्रिंशपत्रमालिखेत् अन्तरे भूपुरं लेख्यं कोसग्रे कराञ्चमल्लिखेत् भद्रकाळीमणुं लेख्यं मन्द्रं प्रत्यङ्गिरात्मकं भद्रकाळीयुक्तमार्गेण पूज्यां प्रत्यङ्गिरां शिवां रक्तपुष्पैः समभ्यर्च्य कवचं जपमाचरेत् सकृत्पठनमात्रेण सर्वशत्रून् विनाशयेत् शत्रवश्च बालायान्ते तस्य दर्शनमात्रतः मासमात्रं जपेद्देवी सर्वशत्रून् विनाशयेत्। यां कल्पयन्तीं भृतीशं रक्षेत् काली त्वधर्वणी दक्षेत् कराळद्वाग्नेयां सदा मां सिंहवाहिनी। यां यां तीशं शता रक्षतु कश्चज्वलास्वरूपिणी नैऋत्यां रक्षेतु सदा मास्मां रुच्रो अणाकचा वारुण्यां रक्षेतु मम प्रजां च पुरुषार्थिनी वायुव्यां रक्षेतु सदा पातु धन्यो मम अकीलका दंष्ट्राकराळवदनकौबेर्यां बडबानला ईशान्यां मे सदा रक्षेत् वीणां च चिन्याज्ञनिबर्हया। उग्रालक्षेद्दातो बाहे मायामन्त्रस्वरूपिणी ऊर्ध्वं कपालिनी रक्षेच्छं ह्रीं हूं फट् स्वरूपिणी। अता मे विदिशं रक्षेत् कुरुकुल्ला कपालिनी। ब्रवीत् सिद्धा सदा रक्षेत् दिवारात्रां विरोधिनी। कुरुकुल्लादु मे पुत्रान् बान्धवानुग्रहरूपिणी। ब्रवीतीप्तग्रह रक्षेत् मदा पुत्रां सर्वमातृजान्। स्वभृत्यान् मे सदा रक्षेत् पायात् सा मे पशुधनात्। अजिता मे सदा रक्षेत् अपराजितकामदा। केशं रक्षेत् सदा प्राणी द्विनेत्राकाशराद्रिका। हालं पातु महाक्रूरा वेगकेशिशिरोरुहान्। भ्रुवु मे क्रूरवदना पायाच्चण्डिप्रचण्डिका। श्रोत्रयोर्यगणं पातु तदा मे शङ्खकुण्डला। प्रेतचित्यासनदेवी पायान् नेत्रयुगं मम। मम नासायुगद्वन्द्वं प्रह्रोक्षस्नुमित्रः। कपोलौ मे सदा पातु भृगवच्छावसेधिरे। ऊर्ध्वौष्टं तु सदा पातु ततश्चेव विभूत्या। अधर्वोष्टं सदा पातु आज्ञातस्ते वचो जनः। दन्तपङ्क्तिद्वं पातु ब्रह्मरूपि कराळिणी। वाचं वागीश्वरी रक्षेत् रसनां जननी मम। चुबुकं पातु मे इन्द्राणी तालुवृक्षस्वकेळिका। कर्णस्थानं मम सदा रक्षतां कम्बुकन्धरा। कण्ठध्वनिं सदा पातु नादब्रह्ममयी मम। जठरं नेन्दिरः पुत्री मे वक्षः पातु कान्तिनी। पातु मे भुजयोर्मूलं जातवेदस्वरूपिणी। दक्षिणं मे भुजं पातु सततं काळरात्रिका। वामं भुजं वामकेशी परायन्ती परावती। पातु मे शूर्भ्रूर्द्वन्द्वं मनस्तत्त्वा प्रीताशति। वाचं वागीश्वरी रक्षयेत् रसनां जननी मम। वज्रेश्वरी तदा पातु प्रक्रोष्टयुगलं मम। मणिद्वयं सदा पातु शत्रुजिकांसया। पायात्करदाराद्वन्द्वं कदम्बवनवासिनी। वामपाण्यङ्गुली पातु हीनस्ति परशासनं। स्वयपाण्यङ्गुली पातु यदवैशी चतुष्पदे। नाभिं नित्या सदा पातु ज्वालाभैरवरूपिणी। पञ्चाशत्निलया पातु मे पार्श्वयोर्युगम्। पृष्ठं प्रज्ञेश्वरी पातु कटिं स्वस्तनितम्बिनी। गुह्या आनन्दरूपाव्या कण्ठं ब्रह्माण्डनायकी। पायान्मम बुधस्थानान् इन्दुमौली मनश्चुपा। बीजं मम सदा पातु दुर्गा दुर्गार्तिहारिणी। ऊरु मे पातु शान्तात्मद्वयं प्रत्यच्यस्लमृद्यवे। वाणी दुर्गा सदा पातु जानुनी वनवासिनी। जङ्घाकण्ठद्वयं पातु यस्य जामीशपातिनाः। गुल्फयोर्युगं पातु योऽस्मान् द्वेष्टिवतस्वतम्। पदं वन्द्वं सदा वियान् मे पद्मा विस्वार्यतच्चितः। कपिप्रेहि सह प्राक्षा पादयोर्युगलं मम। पायान्मम पदद्वन्द्वं वगण्णह्नि शिवग्रहम्। सर्वाङ्गं पातु वाणीया सर्वप्रकृतिरूपिणी। मन्त्रं प्रत्यङ्गिरा कृत्या कृत्या च सुहृदो। पराभिक्षारा कृत्यात्मा शमितं जातवेदशम्। प्रप्रेतशल्यात्मेदमितो नाशयामसि। वृक्षातिप्रतिरूपात्मा शिवं दक्षिणतस्मृति। अभयं सततं पश्यात् वक्त्रवृत्तरदो गृहे। भूमिप्रेतपिशाच्यान् प्रेषितान् जाहि मां। भूतप्रेतपिशाचादि परतन्त्रविनाशिनी। पराभिचारशमनी धारणात् सर्वसिद्धिदम्। भूर्जपत्रे स्वर्णपत्रे लिखित्वा धारयेत्यति। सर्वसिद्धिमवाप्नोति सर्वत्र विजयी भवेत्। एकवृत्तिं जपेद्देवी सर्वरुज्यपता भवेत्। भद्रकाली प्रसन्ना भूताधिष्ठफला भवेत्। पन्तिग्रेशप्ररात्रं चोरे द्रव्ये च राष्ट्रकम्। महाज्वरे सप्तरात्रम् उच्चाटने मासमातृका। महाव्याधिनिवृत्तिस्या मण्डलं जपमाचरेत्। पुत्रकार्ये मासमात्रं महाशत्रुत्वमण्डलात्। युक्तकार्ये मण्डलं स्वाध्यायं सर्वेषु कर्मसु। अस्मिन् यज्ञे शवावाह्या रक्तपुष्पः समर्चयेत्। नत्वा न कर्तुमर्हसि इषुरूपे गृहात् सदा। सात्तालये सक्षुष्वते स्वगृहे गेहिणी स्थले। निगनेत्यम् ईतरिष्यति तदत्तं प्राप्यासु मे। मासोऽशिष्टश्च द्विपदमेव किञ्चिच्चतुष्पदम्। माज्ञातिरनुजानस्यान् माशावेशि प्रवेशिनः। बले स्वप्नस्थले रक्षेत् यो मे पापं चिकित्सति। आपादमस्तकं रक्षेत्तु मेव प्रतिदावतु। प्रतिशरप्रतिकावतु कुमारा इव भ्रुतृग्रहान्। मूर्तान् वेचां स्फोटयवदां येषां कुले कहि। यो मे मनसा वाचा यच्च पापं चिकित्सति। तत्सर्वं रक्षसां देवी जहि शत्रूं दशता मम। कट्पट्जहि महाकृत्ये विधूमाग्निसमप्रवे। देवदेवी महादेवी शत्रून् विनाशय। त्रिकालं रक्षणां देवी पठतां पापनाशनं। सर्वशत्रुक्षयकरं सर्वव्याधिविनाशनम्। इदं तु कवचं ज्ञात्वा जपेत् प्रत्यङ्गिरारुचम्। सदलक्षं प्रजस्त्वापि तस्य विद्यान् सिद्ध्यति। मन्त्रस्वरूपा कवचम् एककालं पठेद्यति। भद्रकाली प्रसन्नात्मा सर्वाभीष्टं तथापि। महाबन्धो महारोहि महागिरन्त्यादिपीडने कवचं प्रथमं जप्त्वा पश्चाद्रुगजपमाचरेत्। पक्षमात्रा सर्वरोगा नश्यन्ति एव हि निश्चयम्। महाधनप्रदं पुंसां महादुःस्वप्ननाशनम्। सर्वमङ्गलदं नित्यं वाञ्छितार्थफलप्रदम्। कृत्यातिप्रोक्षिते करस्ते पुरस्ताद्याहायात्यति। प्रेक्षितं प्राप्य जाटिति विनाशं प्रत्तातिः। सकृशोक्तविधानेन प्रतिष्ठाप्य हितासनम्। त्रिकोणकुण्ठेशावाह्य षोडशैर्वुपचारतः। यो मे शुरोति मन्त्रेण कट्पटजिहीति मन्त्रतः। हूनेतैयुतमन्त्रेण यन्त्रस्य पुरतो द्विः। शाणादावेशमाप्नोति भूतग्रस्तकळेबरे। विपीतकमशामार्कं विषवृषसमुद्भवम्। कुलूसीं विकदं कान्तमं कोलं निम्बवृक्षकम्। त्रिकटं शाक्षपं चिक्रुं लशुनं रामगम्बलम्। पञ्चचरुपिषु सम्पाद्या आचार्यचकितशुचिः। धनमेव सहस्रं तु हानेत्यतिसमाहितः। सशत्रुमित्रपुत्रादियुक्तो यमपुरीं रजेत्। शत्रुकृत्ये चैवमेव हूणेत्यादिसमाहिता। सशत्रुमित्रपुत्रादियुक्तो यमपुरीं रजेत्। ब्रह्माभिरक्षितुं नैव शक्त्यः प्रीतिनिवर्धना। महत्कार्यसमायोगे एवमेवं साचरेत्। तत्कार्यं सभवं प्राप्य वाञ्छितान् लभेत् सूतिः। इदं रहस्यं देवेशीं मन्त्रयुक्तं तवाङ्गे। शिष्याया भक्तियुक्ताया वक्तव्यं नान्मे वहि। निकुम्बला इन्दिरजिता कृतं जयरिपुक्षयेत्। श्रीप्रत्यङ्गिरा कवचं सम्पूर्णम्।